ओम नमो भगवते वासुदेवाय। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यदोऽन्वयातिरतरच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरघोरसिगा भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेति तन्मयतयोतरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसारमेघम् अध्यात्मदीपमतितितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनाम्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थितदद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवा तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासदां पुरदो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय शेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् वदांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। चतुर्स्कन्धः अथ प्रथमोऽध्यायः। मैत्रेय उवाच मनोस्तु शतरूपायां तिस्रः कन्याश्च जग्निरे आकोतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः। आकोतिं रुचये प्रादात् अभिभ्रातृमदिं नृपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः प्रजापति स भगवान् रुजिस्तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेण समाधिनां यस्तयो पुरुषः साक्षात् विष्णुर्यञ्जस्वरूपधृक् या स्त्री सा दक्षिणा भूदेरंशभूदानपायिनीम् आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषं स्वायम्भुवो मुदा युक्तो रुचिर्जग्राह दक्षिणां तां कामयानं भगवानुवाहयजुषां पतिः तुष्टायां तोषमापन्नो अजनयद्वादशात्मजान् तोषप्रतोष सन्तोषो भद्रशान्तिरिडस्पतिः इद्मः कविर्विभुस्वह्नः सुदेवो रोचनो द्वशत् तुषिता नाम ते देवा आसन् स्वायम्भुवान्तरे मरीचिमिश्रा ऋषयो यज्ञः सुरगणेश्वरः प्रियव्रतो तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनपुतॄणाम् अनुवृत्तिं वृत्तं तदन्तरम् देवहूतिमदातात कर्दमायात्मजा मनुः
तत्सम्बन्धि श्रुतप्रायं भवदागततो मम दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गस्त्रिलोक्यां विततो महान् या कर्दमः सुधा प्रोक्तां नवब्रह्मर्षि पत्नयः तासां प्रसूति प्रसवं प्रोचमानं निबोध मे पत्नी मरीचेस्तु कला सुशुभे कर्दमात्मजां कश्यपं पूर्णिमानं च ययोरापूरितं जगत् पूर्णिमासूदविरजं विश्वगं च परन्दपां देवकुल्यां हरे पाद शौचाद्या भूस्तरिद्दिवः अत्रे पत्न्यननसूयां त्रीञ्जज्ञे सुयशः ससुतान् दत्तं दुर्वाससं सोम अमात्मेश ब्रह्म संभवान् विदुर उवाच अत्रेर्गृहे सुरश्रेष्ठाः स्थित्युत्तपन्द्यहेतवः किच्चिक्षिकीर्षवो जाता एतद्दाख्याहि मे गुरो मैत्रेय उवाच ब्रह्मणानोदितः स्रष्टावतिर्ब्रह्मविदाम्बरः सह पत्न्यायया वृक्षं कुलाद्रिं तपसि स्थितः तस्मिन् प्रसूनस्तवगः पलाशाशोककानने वार्भिः सव्रद्भिरुत्कुष्टे निर्विन्द्याया समन्ददः प्राणायामेन संयम्य मनोवर्षशतं मुनिः अधिष्ठदेगपादेन निर्द्वन्द्वो निलभोजनः शरणं तं प्रपद्येऽहं य एव जगदीश्वरः प्रजामात्मसमां मह्यं प्रयच्छत्विति चिन्तयन् तप्यमानं त्रिभुवनं प्राणायामैदसाग्निनां निर्गतेन मुनेर्मुध्न समीक्ष्य प्रभवस्त्रयः अप्सरो मुन्निगन्धर्व सिद्धविद्याधरोरगैः विधायमानै यशस्सस्तदाश्रमपदं ययुः तत्प्रादुर्भावसंयोग विद्योतीतमना मुनिः उत्तिष्ठन्नेकपादेन ददर्श विबुदर्शभान् प्रणम्य दण्डवद्भूम्बा उपदस्तेर्हणाञ्जलिः वृषहंस सुपर्णस्तान् स्वै स्वैञ्चिह्नैश्च चिन्तितान् कृपावलोकेन हस्स द्वद्वेनेनोपलम्बितान् तद्रोचिषा प्रहिहते निमील्यं मुनिरक्षिणी चेदस्तत्प्रवणं युञ्जन् नस्तावि संहताञ्जलिः श्लक्ष्मया सूक्तया वाजा सर्वलोकगरीयसः अत्रिरुवाच विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुयुगं विग्रहीतदेहाकां ते ब्रह्म विष्णु गिरिशा प्रणतोऽस्म्यहं वत्स्येभ्यः कव एव भवदाम इहोपहूतः एको मयेह भगवान् विबुद्ध प्रदानै चित्तीकृत प्रजननाय कदं नुयूयम् अत्राग्रतास्तनुभृतां मनसोऽपि दूराः ब्रूद प्रसीदद महानिह विस्मयो मे मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्रयस्ते विबुधर्षभाः प्रत्याहुश्लक्ष्णया वाजा प्रहस्य तं ऋषिं प्रभो देवा ऊचुः यदा कृतस्ते सङ्कल्पो भाव्यं तेनैव नान्यदा तत्सङ्कल्पस्य ते ब्रह्मन् यद्वैद्यायदि ते वयम् अदास्मदं शबूदास्ते आत्मजालोकविश्रुताः भवितारोऽङ्गभद्रं ते विस्रप्स्यन्दिच्छते यशः एवं कामवरं दत्त्वा प्रतिजग्मुसुरेश्वराः सभाजितास्तयो सम्यक् दम्पत्योमर्षितोत्सतः सोमो भूद्ब्रह्मणोंशेन दत्तो विष्णोस्तु योगवित् दुर्वासा शङ्करस्यांशो निबोधाङ्गिरस प्रजाः श्रद्धा त्वङ्गिरस पत्नी चतस्रोऽसूदकन्यकाः सिनीवालिकुहूराः चतुर्थ्यनुमतिस्तदा तल्पुत्रावपरावास्तां ख्यातौ स्वारोजिषेन्दरे उदत्यो भगवान् साक्षात् ब्रह्मिष्टस्य बृहस्पतिः पुलस्त्यो जनयन् पत्न्याम् अगस्त्यं च हविर्भुवि सौन्यजन्मनि दह्राग्निर्विश्रवांश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्त्विडविडासुदः रावणः कुम्भकर्णश्च तदान्यस्यां विभीषणः पुलकस्य गतिर्भार्या त्रिनः सूदसदीसुदान् कर्मश्रेष्ठं वरीयांसं सहिष्णुं च महामते क्रदोरभिक्रिया भार्या बालङ्किल्या न सूयताम् ऋषीन् षष्टिसहस्राणि ज्वलदो ब्रह्म तेजसाम् ऊर्जायां जग्निरे पुत्रां
वसिष्ठस्य परं तपां चित्रकेतु प्रधानास्ते सप्त ब्रह्मर्षयो मलाका चित्रकेतु सुरोचिश्च विरजामित्र एव च उल्बणो वसुवृद्धाद्यानो द्युमान् शक्त्यादयो परे चित्तिस्त्वद्धर्वर्णपत्नी लेभे पुत्रं धृतव्रतं दद्यश्चमश्वशिरसं भृगोर्वंशं निबोध मे भृगुख्यात्यां महाभागः पत्न्यां पुत्रानजीजनत् दातारं च विदातारं श्रियं च भगवल्पराम् आयतिं नियतिं चैव सुदे मेरुस्तदोरदाद् ताभ्यां तयोरभवदां मृकण्ठप्राण एव च मार्कण्डेयो मृकण्ठस्य प्राणाद्वेदशिरा मुनिः कविश्च भार्गवो यस्य भगवानुशनासुतः त एते मुनयक्षत्तर्लोकान् सर्गैरभावयन् एष कर्दममुद्धौहित्र सन्दानः कदिदस्तवाम् शृण्वद श्रद्ददानस्य सद्य पापकरः परकाम् प्रसूतिं मानवीं दक्ष उभये मे ह्यजात्मजः तस्यां ससर्ज दुःखितृः षोडशामललोचनाकाम् त्रयोदशादार्धमाय तदैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवायैकां भवच्छिदे श्रद्धा मैत्री दया शान्तिर्तुष्टिपुष्टिर्क्रियो नदिः बुद्धिर्मेधाति दीक्षाहिर्मूर्तिर्धर्मस्य पत्न्यः श्रद्धा सुदशुभं मैत्री प्रसादमभयं दया शान्तिं दुःखं मुदं तुष्टिः स्मयं पुष्टिरसूयदाम् योगं क्रियोन्नतिर्दर्पम् अर्थं बुद्धिरसूयदा मेधा स्मृतिं तिदीक्षातु क्षेमं ह्रीप्रश्रयं सुतम् मूर्तिः सर्वगुणोल्पत्तिर्नरनारायणावृषि ययोर्जन्मन्यदो विश्वम् अभ्यनन्दत् सुनिर्व्रतम् मनांसि कुकुबो वाताः प्रसेदु सरितोद्रयः दिव्यवाद्यन्दतूर्याणि पेदुकुसुमवृष्टयः मुनयस्तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः नृत्यन्ति स्म स्त्रियो देव्य आसीत् परममङ्गलम् देवा ब्रह्मादयः सर्वे उपदस्तुरभिष्टवैः देवा ऊचुः यो मायया विरचितं निजयात्मनीदम् के रूपभेदमिव तल्प्रतिचक्षणाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यधिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणाननुमेय तत्त्वका दृष्ट्यादभद्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्ताद भगवन्दावभिष्टुतौ लब्धावलोकैर्ययतुरर्चितौ गन्धमोदनम् ताविमौ वै भगवतो हरेरंशाविहागतौ भारव्ययाय च भुवः कृष्णौ यदुकुरुद्वहौ स्वाहाभिमानिनश्चाग्नेर् आत्मजां स्त्रीनजीजनल् पावगं पवमानं च शुचिं च कुदभोजनम् तेभ्योऽग्नयः समभवम् चत्वारिंश्च पञ्च च त एवैकनोपपश्चाशत् सागं पितृपितामहैः वैतानिके कर्मणि यन्नाम् अभिर्ब्रह्मवादिभिः आग्नेय इष्टयो यज्ञे निरूप्यन्ते ते अग्निश्वाता बहिर्षद सौम्यापिदर आजवाः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वदाम् तेभ्यो ददार कन्ये द्वे वयुनां धारणीं स्वदाम् उभेते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सदी भवं देवमनुव्रताम् आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्य प्रतिरूपे स्वे भवायानागसेरुषा अप्रौढैवात्मनात्मानम् अजहाद्योग संयुता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थ स्कन्धे विदुर मैत्रेय संवादे प्रथमोऽध्यायः। श्रीहरे नमः गोपिका जीवन स्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। थैंक यू।